कल्याण निथये निथयेर्थिनां श्री वेंकट निवासाय श्रीनिवासाय ते नमः। श्रौता स्मार्ता आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विदे विखनसे नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये। श्री गोविंद गोविंद गोविंद। अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिक्षेत्रे वेंकटाचले कल्याणमंडपे भगवत भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांड नायकस्य श्रीभू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवम् अस्य यजमानस्य अंदरू मी गोत्राన్ని మనసులో స్మరించండి। మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి। అందరూ చెప్పండి। మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య क्षेमस्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं सत्संतान सौभाग्य सिद्ध्यर्थं राजद्वारे राजमुखे सर्व अनुकूल सिद्ध्यर्थं श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवं श्री वैखानस भगवच्छास्त्र मार्गेण आचार्य मुखेन अहं कारयिष्ये। सर्वं श्री श्रीनिवास अर्पणमस्तु। पंकज कंभुकंठम ब्रह्मेश
यमरदम् अमृतं भजामि भृग्वत्रिगस्य ममरीचमध्ये स्थित्वा सने कुसमये समुधीरयन्तम् श्रीशास्त्रसामखिलं विखणो मुनीन्द्रं भूयो नमामि भुवनैक गुरुं प्रसन्नं श्रीमते विकनसे नमः भृगुमरीच अत्रिगस्येभ्यो नमः शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य त्वरितवक्त्राद्या पारिषत्याः परश्वतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये श्रौतस्मार्तादिकं कर्मनिखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विखरसे नमः ॐ भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवदानुगृहीतो भगवदानुध्यातो भगवन्ध्यात्मा भगवत्कर्म करिष्यामि तद्भगवान् न मन्यतां प्राणानायम्या अस्य देवदेवस्य भगवतो नारायणस्य श्रीदेवपुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतारस्वरूपस्य श्री भूनीलासमेत श्री श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यञ्चकर्मणि स्तण्डिलपरिधिपरिस्तरण सर्वोपकरण सुत्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धिपुण्याः वाचनाख्यं कर्मकरिष्यन्नादो निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेन आराधनाख्यञ्चकर्मणि तरङ्गकनकाराधनं करिष्ये ओम धारासुरप्तशुरमानशेषु तरच्चरिच्च परिपूरितेषु अपोभिगृह्णन् प्रतिमातकिष्ये कृणोमि दत्ताकं सुचरकं सुधर्मा इदमा शुभतमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः येते शतंवरणये सहस्रयज्ञया पाशावितना पुरुत्रा तेभ्यो न इन्द्रस्य विदोदविष्णर्विश्वे देवामञ्जन् भरतस्वस्या अस्मिन् कुम्भे बुम्बरणमावाहयामि प्रचेतसमावाहयामि रक्ताम्रधरमावाहयामि जातस्पतिमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्ताम्रधराय नमः जातस्पतये नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं सिंहचक्रसमन्वितं जगापतिं शृङ्गकेतं सुपुष्पर्थवाहनं पूर्वाडोद्भवं देवं दक्षिणामुखवर्चयेद आग्नेयो यस्मात् जामहे त्वा विश्वे सदात्वं महितो न शुम्भो वैराजन्ते सुहदनिधत्तां प्रीष्यामदेशो विवधानामनादर्यामे शस्तान्दनितां दधातु पद्माकारमण्डले मुम्बोः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुभाजनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जयामावाहयामि सूत्रपति समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः पिताय नमः नित्यानुभाजने नमः सूत्रवत्यै नमः जयायै नमः सूत्रपतिका समेत श्री विश्वक्सेनाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्माद्राण्यमपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां परसमाप्त्येन कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भरणज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षरम् अस्तु प्रजापति प्रजदां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां शुभानि ओम अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा नदधे पदं समूढमस्य भागं सुरे त्रीणि पदां विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति गतो व्रतानि पस्पशे इन्द्रस्य यज्ञस्सखाः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरातरं तद्विप्रासो विपञ्चमो जाग्रवागं सस्समिन्धरे विष्णोर्यत्परमं पदं द्रविणोदात् द्रविणसस्तुरस्य द्रविणोदात् सनरस्य प्रियं सदे द्रविणोदा वीरपदे मिषन्नो द्रविणोधारा आसदे दीर्घमायुः भद्रं गृणी विस्तृणयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्त्रीरङ्गैस्तुष्टवागं सस्तनोभिर्विषेम देवहितं यदायुः शतमिन्न शरदो अन्तिमेवा यत्रानश्चक्राजरसं तनूनां पुत्रासो चित्रपितरो भवन्ति मानो मध्यारे सदा यक्कन्तोः अदिदर्द्युमृदिदरन्तरिक्षमतिधर्मादा सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदिदर्जातमदिदर्जनित्वं यत्पुण्यं नक्षत्रं दद्भट्कुर्मेदोमव्युषं यदा वै सूर्यपदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कर्मेद यत्कारी स्यात् पुण्याः एव कुरुते ओम भूः
भूर्भवस्वरोमस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यञ्चकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रमन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ भूः भूर्भुवस्सवरां पूर्वोक्तकर्मणि पूर्वोक्तयमानाय पुण्याहं स्वस्तिं भवन्तो भ्रमन्तकर्मणि स्वस्तिं पुण्याहं स्वस्तिं भवन्तो भ्रमन्तकर्मणि स्वस्तिं पुण्याहं स्वस्तिं भवन्तो भ्रमन्तकर्मणि स्वस्तिर्ध्यास्महव्येर्नमथोपसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधाने हविषा वर्धयन्तः सदञ्जीमे मित्रतः समीराः ॐ भूः भूर्भुवस्सवरां पूर्वोक्तकर्मणि पूर्वोक्तयमानाय पुण्याहं वृद्धिं भवन्तो भ्रमन्तकर्मऋद्ध्यतां पुण्याहं वृद्धिं भवन्तो भ्रमन्तकर्मऋद्ध्यतां पुण्याहं वृद्धिं भवन्तो भ्रमन्तकर्मऋद्ध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्जे तथातर महेरनायचक्षसे यो वश्यवतमोरसस्तस्य भार्यते हनः उशतीर्व मातरः तस्मा अरङ्गमामवोजस्य क्षया यजन्वथा आपो जनयथा जनः ओम पवमानस्वर्जनः पवित्रेण विदर्शनिः यः पोदा सपनातुमा पुनन्तु मा देवजनाः पुनन्तु मनमोधिया पुनन्तु विश्व आयमः जातवेदः पवित्रपदे पवित्रेण पुनाहिमा शुक्रेण देवनीत्यते अग्ने कृत्वा कर्दो कुम्भृन् यत्ते पवित्रमर्चिषि अग्ने वितदमन्तर ब्रह्मदेन पुनीमहि उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहि वैश्वदेवी पठति देव्यागात् यस्यै वक्मे स्तनवो वीतपृष्ठाः तया मदन्तस्सदमार्त्येषु वयक्कस्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मापुनात् द्वातः प्राणेनि शिरोमयो भूः द्यावा पृथिवी पिचसापयोभिः अर्धावने जिग्नये मा पुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्टैर्ते ममन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपनता येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानी रुध्येति ऋषिभिः संहृतकं रसं सर्वकं सपूतमस्यादि सुतिदं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मथोदकं पावमानी स्वस्त्यजनीः सुदुःखा हि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणे स्मृतकं हितं पावमानीर्तिशन्तु नः इमं लोकमथा अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्यजनीः सुदुःखा हि घृतश्चितः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तम प्राजापत्यं पवित्रं शतोत्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनीति सहमापुनात् सोमस्वस्त्यावरुणः समीत्स्या यमो राजा प्रमृणाभिः जातमेधामूर्जगिन्त्यापुनात् तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये नैमी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तुद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्रात्यान्तिषि देवार्त्वयो मार्जयन्तान् दक्षिणायान्तिषि मासा पितरो मार्जयन्तां प्रतीत्यान्तिषि गृहा पशवो मार्जयन्ताम् उदीत्यान्तिस्यामवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायान्तिषि यज्ञः संवत्सरो यज्ञमदर्मार्जयन्तामतोधराधरेर्नायेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्य दन्तोः तमकृतुम्बस्य दिवेतशोको धातुप्रसादान् महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चितः समिधः सप्त जिह्वाः सप्त इमे लोका येषु चरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्ता अतः समुद्रागिरयश्च सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतस्य विश्वामोषधयो रसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मादेवानां पदवेकमेना प्राणां महिषो मृगाणां श्येनो गृध्रानागस्तुतधर्वणानागं सोमः पवित्रमत्येतरेभन्ने वास्तोष्पदे प्रतयानि यस्मान् स्वावेशो अनमेवो भवानः यत्वेमहे प्रतिदन्नो चतुष्वशन्नयेधिद्विपदे सञ्चतुष्पदे वरुणाय नमः विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
क्रमणि प्रतिसरबन्धनदेवताराधनं करिष्ये ओम यमर्पयन्ति मनयो हविर्योजो हि दानरविधा विराजन्ने तम्मयदोषायस्याननाग्नं विपनानि पतन्तु ओम शेषमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्राधिष्ठानदेवताभ्यो नमः शेषाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओम स्वस्ति नो मिमीतामश्विना भगस्वस्ति देव्यतेतरनर्वणाः स्वस्ति पूषा असुरो तथा धनस्वस्तिन्द्यामा पृथिवी सुचेतुना स्वस्तये वायुमपप्रमामहे सोमं स्वस्ति भुवानस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवा आमन्त्रभवस्वस्तये स्वस्ति नो रुद्रः पात्तं हासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति मन्धामनोजरेम सूर्याचन्द्रमसा विव पुनर्दधदाज्ञादाजानदा सङ्गामेमहि स्वस्त्यानन्तार्क्षमरिष्टनेमिं महद्भूतं वाक्यसन्देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहद्यशोनावामिवारोहेम अम्भोमुचा माङ्गिरा सङ्गयं च स्वस्त्यात्रेयं मनासा चदार्क्ष्यं प्रियातवानिश्वरणं प्रपद्ये स्वस्तिशं बाधे स्वभायन्नो अस्तु शुभागुं शुभाम्
कर्णाटकस्य श्री भूनिरासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यंजकर्मणि उपासनाग्नु अग्निप्रतिष्ठापनं करिष्ये। ओम जेतोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्ध आशीर्वान् ममक्ते इंद्रशुद्धो न आगहि शुद्ध शुद्धा विरोधिमिः शुद्धोर्यं निधार्य शुद्धो ममत्ति सोम्यः इंद्रशुद्धो हिनोर्यं शुद्धो रत्नानि दाशुति शुद्धो वृत्राणि जग्नसे शुद्धो वाजं शिदासुति मयि देवात्रमिणमाजिदन्तां मय्या शिरस्तु मयि देवहोतिः दैव्याहोतारामणयन्त हव्याकोति सत्यामन सोमे अस्तु ये नोमानिकांकतमच्चनाहं विश्वे देवासो अधिभोजदामि देवी शरणमेरणकृणोत विश्वे देवास यहमीरयध्वं माहास्महि प्रजगामातनो धर्मारधामत्वशते सोमराजन् जातवेदो भुवनस्य रेतयः सिञ्च तपसो युज्य निश्यते अग्निमश्वत्थाद्रिहं व्यवाहकं शमे गर्भाञ्जनगिन्योमयो भूः घृतप्रतीको कृतयो निरिग्निकृतैः समिद्धो कृतमस्यान्नं घृतप्रशस्त्वाजरितो वहन्ति देवानि अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुमा ब्रह्मजिज्ञानं प्रथमं पुरस्तात् तुषेमतः सुरजो वेन आवः सबुद्ध्या पपमा अस्मिष्टा सतश्च यो नमस्तश्च विमः ओं भू ब्रह्मणमावाहयामि ओं भव प्रजापतिमावाहयामि ओं समपितामहमावाहयामि ओं भूर्भुवस्वरहिर्भमावाहयामि ब्रह्मणे नमः इदमासनं सोमो धेनुकं सोमो अरवन्तमाशकं सोमो वीरङ्करमन्यं ददात् साधन्यं विदत्यकं सभेगं तिस्रमणं योदना च तस्मै ओं भूस्वममावाहयामि ओं भवर्यज्ञाङ्कमावाहयामि ओं सवृन्दमावाहयामि ओं भूर्भुवस्वश्चन्द्रमावाहयामि सोमस्य गीतामासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्पन्नाकस्य पृष्ठेतमानोऽस्ति सप्तर्षीणाकं सुहृदां यत्रलोकस्तत्रेमं यज्ञं गिनमानं च धेः ओं प्रोक्ष्या सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्पन्नाकस्य पृष्ठेतमानोऽस्ति सप्तर्षीणाकं सुहृदां यत्र लोकस्तत्रेमं यज्ञं गिरवानं च धेः ओं प्रोक्ष्या पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः परुषरस पवित्रे स्तो वैष्णव्यो देवसवितप्रथमपनात् पच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो नेमिरग्रे भवो अग्ने गोमोग्रयमं यज्ञं निहिताग्ने यज्ञमिदन्धत्त युष्मानिन्द्रो वृणीत पुत्रतूर्ये यूयमिन्द्रमवृणीर्थं त्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि नारायणमावाहयामि ब्रह्मण्णप्रणेष्यामि गिरमानवाचं यच्छा प्रणयज्ञं देवतावर्धयत्पन्नाकस्य पृष्ठेतमानोऽस्ति सप्तर्षीणाकं सुहृदां यत्र नागस्तत्रेमं यज्ञं गिरमानं दधेः ओं प्रणया सोमापप्रणेष्यामि गिरमानवाचं यच्छा प्रणयज्ञं देवतावर्धयत्पन्नाकस्य पृष्ठे यजमानोऽस्तु सप्तर्षीणाकं सुहृदां यत्र नागस्तत्रेमं यज्ञं गिरमानं दधेः ओं प्रणया कोमः प्रणितसमप्रणयत्वापो देवी प्रणयानि यज्ञकं सकं साधयन्तुनः इदं वदन्ति कृतपष्टां वदाकसहस्रभूषं गिरमानेऽन्यञ्चरीः कोवो जिनक्ति समो जिनक्ति संविशन्तान् देवीरविषपात्राणि नेमयत्यायि प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतावाहयामि रुद्रानावाहयामि अपावोपस्पृश्य श्रीमहाविष्णुमावाहयामि बृहत्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवत विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभाये प्रजापतये कृष्णोभामि ब्रह्मणे कृष्णोभामि इन्द्राय कृष्णोभामि अग्नये कृष्णोभामि सोमाय कृष्णोभामि अग्नये कृष्णोभामि सोमाय कृष्णोभामि अग्नि सोमाभ्यां कृष्णोभामि प्रजापतये कृष्णोभामि ब्रह्मणे कृष्णोभामि इन्द्राय कृष्णोभामि वसुभ्यो कृष्णोभामि वरुद्भ्यो कृष्णोभामि रुद्रेभ्यो कृष्णोभामि आपावोपस्पृश्य श्रीमहाविष्णवे कृष्णोभामि बृहत्पतये कृष्णोभामि मित्राय कृष्णोभामि वरुणाय कृष्णोभामि आदित्येभ्यो कृष्णोभामि अश्विभ्यो कृष्णोभामि पूष्णे कृष्णोभामि कक्षाय कृष्णोभामि कक्षदेवत सोमाय कृष्णोभामि उपासनयज्ञाय कृष्णोभामि यज्ञदेवत विश्वेभ्यो देवेभ्यो कृष्णोभामि सर्वदेवेभ्यो कृष्णोभामि आद्यं तृप्यधिस्त्रयामि जलं तृप्यधिस्त्रयामि अग्नेत्योदरसि समिदश स्वाहा अमृतमसिमारुणमसि अन्तरितकं रक्षोऽन्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातयः चित्तदिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा वाक्पदिस्थापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्ताद्विदापनात् तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वा अभ्यर्च्या अक्षता आच्या चरुभिः शतं च सहस्रं च यदं च नियतं च प्रयतं च अर्पदं च न्यर्पदं च समुद्रस्य मध्यं च अन्तस्य परार्थस्य इमामे अग्निष्टगाधेनव सन्तु इन्द्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायमे नमः कुमेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोजसे नमः जनाप्रभवे नमः विसर्पणे नमः
వైశ్వానరాయ నమః జాతవేదసే నమః అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిద ప్రథమా షష్ఠి శతసహస్రాణ్యగితమక్షయమర్పదమానయ అయంత యత్మ ఆత్మా జాతవేదస్తే నేత్యస్వ వర్తస్వజేత వర్తగిదాస్మాన్ ప్రజగా పశుభిర్బ్రహ్మవర్చసేనాన్నాద్యేన సమేధయ స్వాహా వాయువ్యాదాగ్నేయాంతం ప్రజాపతయే స్వాహా నైరుత్యాదీశానాంతం ఇంద్రాయ స్వాహా అగ్నయే స్వాహా సోమాయ స్వాహా అగ్ని సోమాభ్యాగు స్వాహా ప్రజాపతయే స్వాహా బ్రహ్మణే స్వాహా ఇంద్రాయ స్వాహా వసుభ్య స్వాహా మరుద్భ్య స్వాహా రుద్రేభ్య స్వాహా ఆపావోపస్పృశ్య శ్రీ మహావిష్ణవే స్వాహా బృహస్పతయే స్వాహా మిత్రాయ స్వాహా వరుణాయ స్వాహా ఆదిత్యేభ్య స్వాహా శ్రీభ్యాగు స్వాహా పూష్ణే స్వాహా కక్షాయ స్వాహా కక్షదేవత सोमाय स्वाहा औपासन यज्ञाय स्वाहा यज्ञदेवता विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्या ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुव स्व स्वाहा अदितेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसवेतः प्रासावीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री भूनिलासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यक्रमणि उपासनाग्नौ आघारान्ते स्वर मंत्र अक्षर क्रिया दोष प्रायश्चित्तार्थमतो देवादशत्वैष्णवहोमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविद प्रसवा ओम अतो देवा अवन्तनो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विक्रमे त्रेधानदधेमदं समूढमस्यमागं श्री स्वाहा त्रीणि पदा विक्रमे विष्णुर्गोवा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि वस्यतो ओम राणि वस्पशे इन्द्रस्य गित्यस्य घा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिवे विचक्षुणादर्ग स्वाहा तद्विप्रासो विण्यमो जाग्रवागं सस्यमिन्धरे विष्णोर्यत्र मम्बरग स्वाहा ओम भू स्वाहा ओम भव स्वाहा ओम सव स्वाहा ओम भूर्भुव स्व स्वाहा अदितेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसविद प्रासावीः చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలువ సూర్య తేజపు పతిని మరలా సూర్య తేజపు పతిని మరలా జలజాక్షంబుల సతియును జూచే జలజాక్షంబుల సతియును జూచే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే తారని బింబాధరితో రమణుడు కోరి
చిలుక పలుకులా పలికే తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకులా పలికే తోరపు మేఘపు తురుము విభునితో తోరపు మేఘపు తురుము విభునితో ఆరయ మయూరయానయు బలికే ఆరయ మయూరయానయు బలికే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే सर्वानहं कुलगुरून् प्रणमामि मूर्धना अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रयमानस्य महाजलौकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानाम् एकतमे पृथिव्यप्तेजो वायुव्याकाश अहङ्कारमहदव्यक्ताख्यसप्तावरणीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्टदिक्कजोपरि प्रतिष्ठितानाम् अतल वितल सुतल तनातल रसातल महातल पातालाख्य सप्तलोकानां ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथो भागे महानालायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावतपुण्डरीकवामनकुमुदाञ्जनपुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिक्तन्ति शुण्डादण्डोत्तम्भिरे अमरावते तेजोपते संयमने रक्षोपते सिन्धुपते गन्धवत्यलकापते यशोपतेत्यष्टदेव पुरे विराजते इंद्राग्नियमनिर्दिवर्णवायुकुमेर ईशानाख्य अष्टलोकबालकमरिपालिते लोकालोकाचलपलयिते लवनेक्षुसनासर्पितक्षेरसुत्तोदकाख्य तप्तार्णवपरिवृते जम्भोप्लक्षकुशक्रौञ्च शाकशाल्मलिपुष्पराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयसख्य अदृक्षद्विन्ध्यपारयात्राख्य सप्तकुलपर्वतविराजिते भारतिकिं पुरुषहारीनावृतपत्राश्वकेतुकमालक हिरण्यकर्मणककुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इंद्रकसेरुताम्रगभस्ति पुन्नागगन्धर्व सौम्यवर्ण भरताख्य नवखण्डानां मध्ये भरतखण्डे मम अनेक जन्मसु यः जन्मनि च एतदक्षणपर्यन्तं बाल्ययौवनकौमारवार्तकेशरहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्धं दश पूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित धामा तपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तने सूर्यमण्डल पर्यन्तं कृतरासेन वर्षसहस्रावसाने एकैकदिनापकर्षणक्रमेण सर्वरास्यपकर्षण संहितकाले श्रीहरिलोके निवाससित्यर्थं त्रिगणीकृत अग्निष्टोम अतिरात्राप्तोर्यामशान्तपनवाजपेय पुण्डरीकाश्वमेधाधि शतक्रतुपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विध मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री भूनीलासमेत श्री श्रीनिवास स्वामिनः श्री नोमुनीन्द्रमदानुसारविर्भृक्वादिभिर्मन्वादिभिर्वशिष्टादिभिः दिव्यमहर्षिभिः रिक्तगुह्य धर्मपुराण इतिहास कल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेककोटि ब्रह्माण्डनायकस्य अनंत कल्याण गुणगणगाम्भीर्यस्य दिव्यमंगल विग्रहस्य शंखचक्रशार्ंग कौमोदकी नंदकस्य श्रीमतो वैकुंठनायकस्य श्रीमत वैखानस भगवत शास्त्रोक्त मार्गेण आंगीर सभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अंतर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आंगीर सभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारण भूषस्य मूल प्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्ति स्थितिलय कारण भूषस्य श्री महाविष्णोः परमासुदेव शर्मणः पौत्राय आंगीर सभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आंगीर सभारहस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय दिव्यपीतांबरधराय दिव्यमाल्योभिशोभिताय निजावताराय
स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्य यौवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनौ श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय ऋग्यजस्सामाधर्वण सकल वेदाध्यायिनीं भार्गवत्स्यमन आप्नवान उर्वमेदल पञ्चारुहेय प्रवरान्विता भार्गवसगोत्रोद्भवीं सर्वालङ्कारमयीं सर्वाङ्गना सम्मोहन संसेवित पादारविन्दां श्रीमहाविष्णोः वक्षस्थनिवासिनीं अयोनिजां भृगोः सङ्कल्पतनयाम् उत्तरफल्गुणी नक्षत्रे कन्या रासौ जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां दास्यामि ऋग्यजस्सामाधर्मण सकल वेदाध्यायिनीं काश्यप आवत्सारणै ध्रुवत्रगारुषेय प्रवरान्विता काश्यप सगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवित पादारविन्दां श्रीमहाविष्णोः अत्यन्त मनोहरीम् अत्यन्त सौन्दर्यवतीं बहु श्यामलाङ्गीं कश्यप प्रजापतेः सङ्कल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीं इमां कन्यां दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगीर्षया कन्यां सालङ्कृतां साध्वीं सुशीलाय सुमेधसेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तः अस्तु
लोकरक्षक हेतवे कंठे बध्नामि सुभगे साजीव शरदशतम् श्रीदेव्यै नमः मांगल्यधारण मुहूर्त सुमुहूर्त अस्तु ओम प्रजापति सोमकुं राजानमसृजता तंत्रयो वेदा अन्वसृज्यन्ता तान हस्ते कुरुता अथः सीता सावित्री मांगल्यं तन्तुनानेन लोकरक्षक हेतवे कंठे बध्नामि सुभगे रक्षध्वं भुवनत्रयं भूदेव्यै नमः मांगल्यधारण मुहूर्त सुमुहूर्त अस्तु అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకుంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక మోదముతో నొకమాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక మోదముతో నొకమాని మొదల పోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక ఆది మూలమగు హరి ఆతుమ సేవించక ఆది మూలమగు హరి ఆతుమ సేవించక ఏ దైవములగన్నానేమి సెలవు అతడు లక్ష్మీకాంతుడన్నియు नाशास्ते इदमानो हविर्भिः अहेडमानो वरुणेह भोद्रशकं समान आयु प्रमोषि स्वाहा तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासतीष्ठाः यजुष्टो बृह्णितमस्सोषडानो विश्वान् द्वेषाकं सिप्रमध्यस्वत् स्वाहा सत्तन्नो अग्ने ममो भवति निदिष्टो अस्यां पुषरो व्यष्टौ अवयक्ष्मणो वरुणकं ददानो वेहिमृडेकं सहपनयेति स्वाहा तमग्ने अयास्य यासनमनसा हितः अयासन हव्यमोहितेयानो देहभेजडग् स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ सव स्वाहा ॐ भूर्भुवः स्व स्वाहा अदितेन मम कृष्णाः अनुमतेन मम कृष्णाः सरस्वतेन मम कृष्णाः देवसविदप्रासामि अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्री भूनिलासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यकर्मणि औपासनाग्नौ लाजहोमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रथमा इमान् लाजानामित्यभिकार्याम् ओम इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् ययन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् ययन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधेनागुं रसेनोत्पज्जन्यस्य सुष्मेनोधस्ताममृतागुम् अन् विश्वामुदत्वया मयन्धारावदन्या इव
अतिकाहे महित्विषः इमान् लाजानापपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् ययन्नार्यबभ्रूतेऽग्नौ लाजानापपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा ओम भूस्वाहा ओम भवस्वाहा ओम स्वस्वाहा ओम भूर्भुवस्वाहा अदितेन्मम स्वाहा अनुमतेन्मम स्वाहा सरस्वतेन्मम स्वाहा देवसविदप्रासामीः श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यनिकर्मणि औपासनाग्नौ सर्वप्रागस्थितार्थमतो देवादिषट्मैष्टमहोमं होष्ये अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रुसमा ओम अतो देवा अवन्तनो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विक्रमे त्रेधानदधे पदं समूढमस्य भागं सुरे स्वाहा त्रीणि पदा विक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पश्यतगतो प्रदानि पस्पशे इन्द्रस्य गित्यस्सखा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिमेव चक्षुरादरग् स्वाहा तद्विप्रासो विपण्यमोजाग्रवागं सस्समिन्धरे विष्णोर्यत्परमं पदक् स्वाहा ओम भूस्वाहा ओम भवस्वाहा ओम स्वस्वाहा ओम भूर्भुवस्वाहा अदितेन्वमग्स्ताः अनुमतेन्वमग्स्ताः सरस्वतेन्वमग्स्ताः देवसविदप्रासामीः देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिरासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यनिकर्मणि औपासनाग्नौ कर्मसात् पुण्यार्थम् उपरिष्टादन्तहोमं होष्ये अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रुसुमा एतस्य कर्मणोऽतिरेकं यद्वान्योनि महाकरम् अग्निश्चस्पृष्टकृत्वान् सर्वकृष्टकं जुहोदङ्गरोतु स्वाहा अग्नये स्पृष्टकृते जुहोदहुताहुतीनां कामानाकं समर्पयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रै वादिष्टकं सर्वत्रै वानादिष्टं देवतमस्मै स्वाहा अग्नये स्पृष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा जन्म आत्मनो मिन्दा भूदग्निस्तत्प्रदाः जातमेधावितर्षणि स्वाहा पुनरग्निश्चक्षुर्धात्परेन्द्रो बृहस्पतिः पुनर्मे अस्मनायं चक्षुरादत्तमक्षो स्वाहा इष्टेभ्य स्वाहा पचटनिष्टेभ्य स्वाहा भेषतन्त्रिज्ञै स्वाहा कृत्यै स्वाहा दौराध्यै स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा अर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधोऽस्येधीषीमहि स्वाहा समितसितेजोषितेजोमयेधेः स्वाहा यमस्य धीमहि मृत्योर्मेवाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मेवाहि स्वाहा सोमस्य धीमहि चित्तमेवाहि स्वाहा वायोर्धीमहि प्राणान्मेवाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मेवाहि स्वाहा सप्तदे अग्ने समित सप्तदिक्मा सप्तऋषयः सप्तधाम प्रयाणि सप्तहोत्रा सप्तधात्मा जनन्ति सप्तयो नीरावृत्वा कृतेन स्वाहा प्रतधान विद्वान् निष्टभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भक्तं वेदभक्तं जौर्भक्तं प्रथमे भक्तं वोषधे वनस्पतिगन्धर्वात्रसश्चैव भक्तं अग्निर्जेनं वेदजेनं जौर्जेनं प्रथमे जेर्नं वोषधे वनस्पतिगन्धर्वात्रसश्चैव जेर्नं समन्दाम्बरहरहविना कृतेन समादत्येन समिन्द्रेण विश्वेभिर्देवेभिरङ्क्ताम् दिव्यं नभो गच्छतु यत्स्वाहा आद्यशेषं इन्द्राय जहोमि स्वाहा अग्निस्तृप्यतो वेदस्तृप्यतो द्यौस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्तां वोषधे वनस्पतिगन्धर्वात्रसश्चैव तृप्यन्तां मे दक्षिणपितरपितामहः प्रपितामहश्चाक्षय्यमस्तृप्यन्ताम् अदितेन्ममग्स्ताः अनुमतेन्ममग्स्ताः सरस्वतेन्ममग्स्ताः देवसविदप्रासामीः आवाहनदेवताभ्यो नमः यदासकं यदास्थानं प्रवेशगामि पवित्रमसि स्वाहा पूर्णमसि पूर्णं मे सन्मे भूयात् स्वाहा सर्वं मे भूयात् स्वाहा अक्षतमक्षत्ये जुहोमि अक्षितमसि मामे क्ष्येष्ठाः वरसिष्ठाकपरेष्ठा क्रमवचो अपापथे त्वेषं वचो अपापथे स्वाहा ऊर्ध्वं यज्ञं न यदं माने एकव्रतमत्रमेधामश्मन् पृथिव्या दिवो वा विष्णुमतमा पृथिव्या स्वाहा पश्चिमतः परिधिमपनया दक्षिणतः परिधिमपनया उत्तरतः परिधिमपनया पश्चिमतः परिधिमपनया सर्वाण्यान् प्रसमुख्या गन्धीन् विस्तृत्यार्भिप्रोक्ष्या आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां पुरुषतयस्थदिवं गच्छततो नो वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनगुं शुद्ध्यन्तां देवसदनाम् भूतिस्मादेर्वभदे नित्यगं सर्वयज्ञकृतं भवेत् अग्निमार्पयो भूतिः आदित्यः सोमो नमः त्रयायुनं जमदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं दीर्घायुष्माय बलाय सिताय शतं च वर्चसे
त्रयायुषाम् आपोहिष्टामयो भवस्तानपूर्जे तथा दरामहेरणाकितक्षणे योमस्य परमोरसस्तस्य भारगदेहनः विचतीर्वमात्रः तस्मा अरङ्गमामपो यस्य क्षणाय जन्मथा आपूजनयथा जनः यत्तेऽग्ने तेजस्तेनाहं तेजस्वी भूयासं यत्तेऽग्ने वर्चस्तेनाहं वर्चस्वी भूयासं यत्तेऽग्ने हरस्तेनाहं हरस्वी भूयासं मय मेधामय प्रजामय यज्ञस्तेजो दधातमय मेधामय प्रजामयेन्द्रयेन्द्रयं दधातमय मेधामय प्रजामय सूर्यो भ्राजो दधात मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुदासनाय कृतमया देव परिपूर्णतरस्तरे प्रायश्चित्तान्यशेषानुहोम कर्मात्मकानि वैतानि शेषावशेषानां कृष्णानुस्मरणं ब्रह्मकायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः यदा सुखं यदा स्थानं प्रवेशयामि अग्निपुरुषाय नमः आच्योपहारं निवेदयामि गुरोपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు.
పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. జవరాలే పెండ్లి కూతురు పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కల జవరాలే పెండ్లి కూతురు పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పేరంటాండ్ల నడిమి విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వినే పెండ్లి